जनकं च वन्दे च विष्णुं च भगवहरं च सर्वसर्वैकनाथं च नमस्ते सदैव देवताभ्यं स्वाहा नमस्ते नमो नमः। नमामिदं च लीलादोषङ्कमध्यतकमले च रत्नसिंहासनस्थं च सर्वालङ्करितं च नमोदिनं जाग्रदिनं च ब्रह्मादिं वेद्यं च वेदानां च सारमेकं च सकलगुणयुक्तं च ब्रह्मदारु स्मरामि। ॐ नमामिदं च देवताभ्यो नमो नमः। नमामिदं च नीलाचलनिवासाय च नित्याय परमात्मने च बलभद्र च सुभद्राभ्यां जगन्नाथाय ते नमः। जगन्नाथे च सर्वविद्यार्थे नमः स्वाहा जगन्नाथाय नमो नमः। नमामिदं च जातरुद्रगिनिभं जातरुद्रपुरजलङ्गं च प्रसमगरभीतिं च हस्तं प्रसन्नं च पद्मासनं समस्तास्तुतमगणि च व्याघ्रकृते प्रसानं च विश्वाद्यं विश्ववन्द्यं च निखिलभयहरं च पञ्चवक्त्रं त्रिनेत्रं च स्वाहा त्रिनेत्राय नमो नमः। नमामिदं च वन्दे गोमाकुलगुरुकारणं च वन्दे पुनगप्सरमृगधनं च वन्दे पशूनां पतिवन्दे वन्दे मुकुन्दप्रियं च वन्दे सुजनाभिराय च वरदं शिवं शङ्करं च नमः शिवशङ्करदेवदत्तं स्वाहा दिवं रुद्राय नमो नमः। ॐ नमामिदं च दासपर्ण्याभ्यां विनतदर्भासिनीं च सर्वलक्षणसम्पन्नं च मदन्दकृतशेखरं च शङ्खचक्रधरं च बालं स्वरूपनिवीन्यं च महिषां सिंहवाहिनीं कलकलत्रिपाठकैः च सिद्धैः देवतगणैः च कुमारीं च स्नेहितां च सर्वकामप्रदां दुर्गां च प्रदादिभक्तवत्सलं च नमो दुर्गादेव्यं च कृत्यसे स्वाहा नमो दुर्गादेव्यं च नमो नमः। ॐ नमामिदं च चण्डी मंगलाकाली भद्रकाली कपालिनी दुर्गा शिवा समाधत्रीं च स्वासदा नमस्तुते। नमो दुर्गादेव्यं कृत्यसे स्वाहा नमो दुर्गादेव्यं च नमो नमः। ॐ नमामिदं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके च गणदेवके गौरीः नारायणी च नमस्तुते। नारायणी देवदेवताभ्यं कृत्यसे स्वाहा नमो नारायणी देवताभ्यं नमो नमः। नमो तुलन्दिदेवताभ्यं च नमो जवाकुसुमसङ्कासं च कश्यपेन च महाद्युतिं च सर्वपापघ्नं च प्रणतस्मै च दिवाकर नमो दिवाकर देवताभ्यं कृत्यसे स्वाहा नमो दिवाकराय नमो नमः। ॐ नमामिदं च नमः समर्पित या कुन्दन्तु सारहरधवला च या शीतपद्मासनां या वीणावदनं च या शुभ्रावदनं प्रभृतिं च देवीं वन्दितां च सा भगवती च निशेषिता। नमः समर्पयामि। ॐ नमामि कालकण्ठकाराय च नमामि नित्यं च श्रीदेवदेवताभ्यं कृत्यते नमः दुर्गादेव्यं च कृत्यते स्वाहा नमः दुर्गादेव्यं च नमो नमः। ॐ नमामि दुर्गादेव्यं च कृत्यते स्वाहा नमः दुर्गादेव्यं च नमो नमः। ॐ दुर्गादेव्यं च कृत्यते स्वाहा दुर्गादेव्यं च नमो नमः। ॐ नमामिदं च सरस्वती च मातरिदं च प्रार्थनां कृत्यतिदं च या कुन्देन्दुसारहारधवला या श्वेतपद्मासना या वीणावदनमण्डकरां च या शुभ्रावस्त्रनितां या ब्रह्मशङ्करप्रभृतिभिं च देवी सदा वन्दितां च तामां पातुं च सरस्वती च भगवती च निशेष्य जट्यापहां। नमः श्री देवदेवताभ्यं माता सरस्वती देवताभ्यं स्वाहा नमः सरस्वती देवताभ्यं नमो नमः। ॐ नमामिदं च सप्तभारतमिदं च गायत्री मन्त्रणार्थे महागायत्री च उच्चरणार्थे इदं च स्मरणार्थे कीर्तनार्थे देवताभ्यं च नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं।